चंडिकायै मार्कण्डेयो वाच ॐ यद्विषं परमं लोके सर्वरक्षाकरं नृणां यन्नगं सृजाज्ञातं तन्मे ब्रूहि पितामह ब्रह्मो वाच अस्ति पूजनमं विप्र सर्वभूतोपकारकं दिव्यास्तु गौरं मुञ्जं तत्सुषोणा मुने प्रथमशैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चतुरहण्डे दे कूर्माण्डीरिचतुर्दकं पञ्चमं स्कन्धमाधिरिदे षट्खाचार्यादिरात्रि महागौरी विराटमं नवमं सिद्धिदात्री च नव दुर्गाः प्रकीर्णाः दुःखान्येतानि नामानि ब्रह्मणैव महात्मना नवृणादीयमानं दोषद्रुमन्ते एकतोरणे विषमे दुर्गमेजैव भयादाः शरणं गताः ृणमूषिणाधारेमारूढ़ाजमेजमुसलायुधंगशारंगमुत्तमं ैक्षिणेवारिणी पूर्वं ब्रह्माणि मेरक्षेत्रे शौर्योर्धवासिनीकालिकारक्षणमूले नासिकायां सुगन्धाज उत्तरोष्ठे विसर्जिका अन्तरेजां मृतकला जिह्वायां च सरस्वती कौमारी कण्ठदेशे विसर्जिका कण्डिकां च कण्ठाज महामाय हृदालुके कामाये च भुवनक्षेमवाचं हे सर्वमङ्गला ग्रीवायां भद्रकाले च वृषवंशे धनुधरे नीलग्रीवा वैकण्ठे नलिकां नलकूपरि सन्धयोगकणि नीरक्षे बाहुन्ने भुजधारिणि हस्तयोर्दन्न नीरक्षे दम्बिका च अङ्गुलीषु राजूले नीरक्षे कुशोरक्षे गुरिजुरि सर्वरक्षन् ंगुलेक्षिणी ृणे
देवी कला भवेतस जत रे लोकेश भवराजदा जीवेत वर्ष शतंसा ग्राम अपमृत्यु विवर्तनः नशं देव्या सहस्र वार लोटा विस्फोटकादयः सावरं जगम अंजयव कृत्रिमं चाप्यद्विषम अभिचारान सर्वारणीय मंत्र यंत्र अणिभूतले भूजराशे जराशय वदरजा शोकेशकाः सहयागुल जामाला डाकिनी शाकिनीधा अंतरिक्ष रागो राडाकिन शिवहाबलाः ग्रहभूत शाटा शयक्ष गंधर्वाक्षदा ब्रह्मराक्षस नीला लाख कुष्मांडा भैरवादया दर्शन देत जनादस देख भजे रविचंद्रे मानव नजर भवेरा ज्ञ स्थिर वृद्धि करम बल तुलसा प्रदे सो बेखेदो पंडित भूतले कृपे सत श्रीषण ने उत्पादो गवशंगुरा यावत भूमंडलम तक जे सुशील मनगान तावत दृष्ट मेदिन ज्ञान सुदे उदबोधी देहाते प्रमसानंद सुरे रपोलवा रामोदय नंदिशन महामाया प्रसादः नवदेव परम रूपम शिवेन सम्मोदते अस्त श्रीरास्तोत्रमन्त्रस्य विष्णुर्जी अनुष्टुप् छन्दः श्री महालक्ष्मीर्देवता श्रीरमाप्रीते शुक्रते जगन्नाथस्तोत्रपाठाङ्गदेवी योगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्राणि कपालिणि दुर्गाक्षमा स्वाधात्रे स्वाहा स्वधानुमुण्डे जय वन्दे ब्राह्मणे जय भूगाधिहारिणि जय सर्वगते देवी कार्या दीनमुण्डे मधुकरेण भविताभि विहातु वरदे नमः रूपं देहि जयं देहि यशो देहि किशोरिहि महिषासुरनिर्णाक्षी भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि किशोरिहि रक्तवीरभदे देवे चण्डमुण्डमिनाशिनि रूपं देहि जयं देहि यशो देहि किशोरिहि शुम्भस्यैवनि शुम्भस्य धूम्राक्षस्त्रिवर्धिनि रूपं देहि जयं देहि यशो देहि किशोरिहि वन्दितां हृयोगे सर्वशोभाभिदायिनि सर्वशोभाभिदायिनि रूपं देहि जयं देहि यशो देहि किशोरिहि अचिन्त्यरूपश्रिते सर्वशत्रुविनाशिनि रूपं देहि जयं देहि यशो देहि किशोरिहि नदेभ्यः सर्वावत्य चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि किशोरिहि सर्वतो भक्ति भूमत्मान चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि किशोरिहि चण्डिके सदम्यद्वा मर्षयन्ति भक्तिदः रूपं देहि जयं देहि यशो देहि किशोरिहि आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि किशोरिहि विदेहि दुष्टानाशं विदेहि परम चकयेः रूपं देहि जयं देहि यशो देहि किशोरिहि विदेहि देविघ्राणं विदेहि परमं श्रियं रूपं देहि जयं देहि यशो देहि किशोरिहि सुरासुर शिरोरत्न निकृष्ट चरण्यम्बिके रूपं देहि जयं देहि यशो देहि किशोरिहि प्रत्यावर्तं विश्वसवन्तं लक्ष्मीमन्त अञ्जनं कुरु रूपं देहि जयं देहि यशो देहि किशोरिहि प्रचण्ड दैत्य धर्मग्ने चण्डिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि किशोरिहि चतुर्भुजे परमेश्वरे रूपं देहि जयं देहि यशो देहि किशोरिहि कृष्णेण संस्तुते देवि शश्वत भक्त्यास्ताम्बिके रूपं देहि जयं देहि यशो देहि किशोरिहि हिमाचल सुधानाथ संस्तुते परमेश्वरे रूपं देहि जयं देहि यशो देहि किशोरिहि इन्द्राणि सदा पूजिते परमेश्वरे रूपं देहि जयं देहि यशो देहि किशोरिहि देवि वृन्द अवदण्ड दैत्यधर भविनाशिनि रूपं देहि जयं देहि यशो देहि किशोरिहि देवि भक्त जनोत्तमा दत्तानन्द उदयम्बिके रूपं देहि जयं देहि यशो देहि किशोरिहि पत्रिमनद मान्देहि मनोवृत्त अनुदारिणि दारिणि दुर्ग संसार सागर जगुल भवान् इदं पठित्वा तु महादुर्गमणेन्द्रः कीलक स्तोत्र पाठांगत्वेन जपेदि योगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ विशुद्ध ज्ञान देहाय त्रिवे दिव्यचक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोम आदरारिणे सर्वमेद ज्ञानीय मन्त्राणां अभिशीलनम् सोभिक्षेम मानोनि सदन जागृतपुरः सिद्ध्यन्त्युच्चा कणादीनि वस्तूनि सकलान्ति महादेवेन गंधर्वो जायते नरः न चैवाप्येत दस्तस्य भयं क्वा विहरायते नामृजो व्याधि
उदो मोक्षमवाप्नुयात् ज्ञात्वा प्रारब्ध गुरुवेदं नपुर्वा नुभिनन्दिते ततो ज्ञातवैः सम्बन्धम् इदं प्रारब्ध देवतैः सौभाग्यारो किञ्चित् सौभाग्यादि यत् यत्किञ्चित् तुष्टये धनाजने तत्सर्वं तत्प्रसादेन तेन जा विविधं शुभं शृणे सूर्यप्रे मानेऽस्मि श्रोत्रे सम्बद्धरुच्चकैः भवत्येव समग्रापि तथा प्रारभ्यमेव मेषमर्यं यत् प्रसादेन सौभाग्यारोग्यसम्बलः शत्रुहानि परमोक्ष सूर्यदे सारञ्जनैः ॐ ओम विश्वेश्वरीं जगद्धात्रीं श्री संहारकारिणीं निद्रां भगवतीं विष्णुं रतुलां तेजसः प्रभुः ब्रह्मोवाचो स्वाहा तु स्वाहा गम्भीरं षट्कारस्वरात्मिका सुधारमक्षरे नित्ये श्रीरामाद्रातुलाधिका अर्धमात्रानुचार्य विशेषता अमेव सन्ध्या सावित्री वन्दे विजननीपुरा वै दत्तानि देवी शुभं तैः सृज्यते जगत् ब्रह्मा यतया शुद्धचेतसः ज्ञायन्ते परमानन्दमया ज्ञानं पुराशयः
वाङ्मयान् ब्रह्मसूत्र संस्कारम् दशनम् जलम् सूर्यो वाम शुक्रम् बिन्दु संयुक्त शुक्रयः नारायणे सन्तो वायुशोधयुक्तः मूर्च्छेन वर्णपूर्णस्यां महदानन्ददायकः हृत्कुण्डलिक मध्यस्थान् राजसूर्य समप्रभा ఏకైవ్రవత్రవర్ధనే తస్మాచ్యుచ్యతే ఏకా అథ ఏకోచ్యతే అగ్నేయా రక్షా ఏకా అగ్నేయా రక్షా ఏకా నైకేయీ మంత్రాణాం మాతృకా దేవీ శబ్దానాం ధ్యానరూపిణీ ధ్యానానాం కుందారీ రామ్ పుణ్యానాం శుణ్యగాగ్ని నిత్యానందం ఆశ్రయ చైతాదుర్గా ప్రకీర్తిత రామ్ దుర్గా అందుర్గమాన్ దేవీ ధ్రువాచార విరాజిని రమామేవ వదీదోహం సంసారాణ్ణకారిణీ సాయం రాధ ప్రయుజ్ఞానోగవాపోవతి నిశీయసంజ్ఞాయాం జపతవా సిద్ధిర్భవతి నూతనాయాం ప్రతిమాయాం జపతవా దేవతా సాన్నిధ్యం భవతి నూతనాయాం ప్రతిమాయాం జపతవా దేవతా సాన్నిధ్యం భవతి ప్రాణప్రతిష్టాయాం జపతవా ప్రాణానాం ప్రతిష్టా భవతి భూమాయమన్యా మహాదేవి సన్నిధిర్భవతి మృత్యుం దరతి సమః మృత్యుం దరతి ్రహ్మాణమస్తు తత్వ శివార్పణమస్తు తత్ మహాలక్ష్మీ మహాలగ్నమ్మాణమస్తు